प्रिय भक्तों नमस्कार। यह बात सिद्ध हो चुकी है कि कलयुग में हनुमान जी का आराधना ही एकमात्र ऐसी आराधना है जो सबसे शीघ्र फल देती है। हनुमान जी के नाम का जाप करने से बड़ा संकट दूर हो जाता है। भक्तों की परेशानी चाहे कैसी भी हो, शत्रु भय हो या रोग हो या फिर जीवन से जुड़ी कैसी भी दिक्कत हो, हनुमान जी की आराधना हमेशा फल देती है। जीवन की कोई भी कठिनाई या संकटों को दूर करने के लिए, जीवन में किसी भी मनोकामनाओं की पूर्ति के लिए हनुमान अष्टोत्तर सतनाम का प्रयोग किया जाता है। हनुमान अष्टोत्तर सतनाम का प्रयोग प्रातः काल या रात्रि में किया जा सकता है। स्नान कर शुद्ध वस्त्र धारण कर किसी एकांत स्थान में या हनुमान जी के मंदिर में जाकर आसन पर बैठ जाएं। अपने सामने घी का दीपक जलाएं और सच्चे मन से एक बार इस हनुमान अष्टोत्तर सतनाम का पाठ कर लें या इसका श्रवण कर लें तो यकीन मानिए आपकी मनोकामना हनुमान जी तक तुरंत ही पहुंच जाती है और वो आपकी मनोकामनाओं को पूरी भी कर देते हैं। तो चलिए हम श्री हनुमान अष्टोत्तर सतनाम स्तोत्र का पाठ करते हैं। श्री गणेशाय नमः। ओम अथ श्री हनुमान अष्टोत्तर सतनाम स्तोत्रम्। आंजनेयो महावीरो हनुमान मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्या परिहारः परशौर्यविनाशनः परमन्त्र निराकर्ता परयन्त्र प्रभेदनः सर्वग्रह विनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्वलम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्घीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः
राम सुग्रीव संधाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्नि दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठ मदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्वलम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्घीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः
कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्नि दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठ मदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्व लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्घीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो भीमः
सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्नि दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठ मदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्व लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्गीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः
गन्धमादन शैलस्थो लङ्कापुरविदाहकः सुग्रीव सचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्नि दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठ मदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्व लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः
पंचवक्त्रो महातपः लङ्गीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्निदृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्व लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः
चिरंजीवी राम भक्तो दैत्य कार्य विघातकः अच्छहन्ता कंचनाभः पंचवक्त्रो महातपः लंगीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्नि दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठ मदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्व लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो
दशग्रीव कुन्तलान्तकः लक्ष्मण प्राणदाता च वज्रकायो महादुतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्गीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीव सचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्नि दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठ मदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्व लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः
सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्घीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्निदृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्व लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः
सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्घीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्निदृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्व लम्बमानशिखोज्ज्वलः
गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्घीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्निदृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रापदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेना नायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च
रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्वलम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ताच्च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसद्दशाननः विभीषणप्रियकरो दशग्रीवकुन्तलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अच्छहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्घीकणिभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो भीमः सुरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभुवागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिवाग्निदृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा दशकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेन् शृणुयान्नित्यं सर्वकामानवाप्नुयात्। इति श्रीमदाञ्जनेयाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।